ओम श्री गणेशाय नमः। अथ श्री महादेव स्तोत्र। रुद्राय शितिकंठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुंडाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः। वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यंबकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरं ईशानं शंकरं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दंगं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकंठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागांगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितं अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः संगनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकंठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च
हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेशिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शरवं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शीर्षा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिरमुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपरदिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेशिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय
सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे शिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय
मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शरवं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपरदिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं
त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपरदिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे शिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं
क्षितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपरदिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे शिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शरवं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितं
अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरं ईशानं शङ्करं शरवं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः
योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिरमुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपरदिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे शिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिरमुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम्
अदूरस्थममुं देवं प्रकृतेः परतः स्थितां नमामि सर्वलोकस्थां व्रजामि शरणं शिवां। रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः। वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितं अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं। रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च
हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेशिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरं ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिरमुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम्।